हरिणीं सुवर्णरजस्रजा चन्द्रामिरन्मयीं लक्ष्मीं जातवेतो ममावह जातवेतो लक्ष्मीर्मणपकामिनीः यस्यामिरण्यं विन्ध्येयं कामस्त्वं पुरुषाणाम् अश्वभोर्वामृतवत्यामक्तिनादप्रबोधिनी श्रियं देवीमुपक्वये श्रीर्मा देवीं गृहदा आं सोऽस्मितामिरण्यप्राणामात्रां ज्वलन्तीं धृतां तर्पयन्तीं पद्मे स्त्रिकां पद्मवर्णां त्वामिपोपक्वये श्रियं चन्द्रां प्रभासां यशसां ज्वलन्तीं श्रियं लोके देवदत्तामुदाराम् आं पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नक्षतां त्वां वृणे आदित्यवर्णे तवसोऽधि जातो वनस्पतिस्तववृक्षोऽथ बिल्वः तस्य पदानि तवसानुदन्तु मायान्तरायाच्च वाक्या अलक्ष्मीः उपैतु मां देवसः कीर्तिक्षमनिनाशः तादद्भूतोऽस्मि नास्नेऽस्मिन् कीर्तिविघ्निं दधातु मे श्रुत्विभासामनां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमत्कृञ्च सर्वानिर्नुतमे गृहात् अन्धत्वारादुरादर्शां नित्यपुष्टाङ्गदेशुनीः तीक्ष्मरेगं सर्वभूतानां त्वामिपोपक्वये श्रियम् मनसः काममागोदिं वाचः सत्यमधीमहि पशूनां रूपमन्यस्य महिष्ये श्रियधामशः कर्तव्येन प्रजा भूता वैशम्भवकर्तमा श्रियं वासय मे कुले माधरं पद्ममालिनी आवश्रुदन्तु स्निग्धानि शिक्लीतवशमे गृहे विशदेवे माधरकृष्यं वासय मे कुले आत्मामिष्करणीं मृष्टिं पिङ्गलां पद्ममालिनी चन्द्रामिरन्मयीं लक्ष्मीं जातवेतो ममावह आक्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनी सूर्यामिरन्मयीं लक्ष्मीं जातवेतो ममावह ममावह जातवेतो लक्ष्मीर्मणपकामिनी यस्यामिरण्यं प्रभूतं कावोधास्योऽस्माहानिन्देयं पुरुषाणहं पद्मप्रिये पद्मिनिवर्धहस्ते पद्मालये पद्मदलाय दाक्षे विष्णुप्रिये विष्णुमनोदगोले त्वत्पादपद्मं मयि सन्निरक्ता श्रियै जातश्रिय आनिर्याय श्रियं वयोधनदुभ्यो ददातु श्रियं महानाम् अमृतत्वमायन् भवन्ति सत्यः सवितामि दध्योने ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्।